श्री स्वामी समर्थ, जय जय स्वामी समर्थ। आज आपण ओम ज्योतिर्लिंगेश्वराय भैरव रूपाय भक्तपालनाय नमः हा मंत्र अत्यंत गूढ, सशक्त आणि भक्तांचे रक्षण करणारा आहे। याचा उच्चारच इतका तेजस्वी आहे की एकता क्षणी मनात एक दिव्य कंपन निर्माण होतं। जेव्हा जीवनात अंधार पसरतो आणि कोणी साथ देत नाही असं वाटतं, तेव्हा हा मंत्र सांगतो, मी आहे, तुझ्या पाठीशी उभा आहे। ज्योतिबा महाराजांच्या भैरवरूप कृपेने तुझ्या जीवनात प्रत्येक अंधार तेजात बदलेल। या मंत्रात आपण त्या श्री ज्योतिर्लिंगेश्वर ज्योतिबा महाराजांना वंदन करतो, जे स्वतः भैरव स्वरूप शिवशक्तीचे तेजस्वी रूप आहेत। ते भक्तांचे सर्व संकटांपासून रक्षण करतात, त्यांच्या जीवनात स्थैर्य, धैर्य आणि देवी शक्ती जागवते। हा मंत्र म्हणजे रक्षण, शक्ती आणि प्रकाश यांचं एकत्र रूप। भैरव रूपाय म्हणजे संकटनाशक रूप। ज्योतिबा या मंत्रात आपल्या भक्तांवरील प्रत्येक संकट स्वतःवर घेतात। जीवनात जेव्हा सर्व मार्ग बंद वाटतात, तेव्हा हा मंत्र देवी मार्ग उघडतो। कार्यात, करिअरमध्ये किंवा नातेसंबंधात येणारे अडथळे दूर होतात। हा मंत्र विजय आणि यशाचं दीप पेटवतो। ज्योतिर्लिंगेश्वर या नावातच अर्थ दडलेला आहे, जो अंधारातही प्रकाश देतो आणि दिशाहीनतेत दिशा दाखवतो। या मंत्राने ध्यान केल्यास मनात गूढ शांतता आणि आनंद निर्माण होतो। हा मंत्र जपल्याने मनातील भीती, असुरक्षितता आणि अस्थिरता नाहीशी होते। व्यक्तीला स्वतःच्या शक्तीवर विश्वास निर्माण होतो। तुमचं एक सबस्क्राईब म्हणजे आणखी एका भक्तांच्या जीवनात प्रकाश आहे। सबस्क्राईब करा आणि ज्योतिबाच्या कृपेचा दिवा सगळीकडे लावा। हा मंत्र ऐकून जर मन शांत झालं असेल तर हे लक्षात ठेवा, तुम्ही फक्त ऐकणारे नाही तर ज्योतिबांच्या कृपेचे दूत आहात। सबस्क्राईब करून भक्तीचं एक पाऊल पुढे टाका। चला तर मग या मंत्राला सुरुवात करूया। तत्पूर्वी तुम्ही या चॅनलवरती नवीन असाल तर चॅनलला लाईक, सबस्क्राईब आणि कमेंटमध्ये श्री स्वामी समर्थ ओम ज्योतिबाय नमः असे लिहा। ओम ज्योतिर्लिंगेश्वराय भैरवरूपाय भक्तपालनाय नमः। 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 ॐ ज्योतिर्लिंगेश्वराय भैरवरूपाय भक्तपालनाय नमः। ॐ ज्योतिर्लिङ्गेश्वराय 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 भैरवरूपाय भक्तपालनाय नमः।